श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिरहर्दिवन्तो ष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे आदौ तावत् माम् आत्मनः इच्छति इत्येतस्मिन्नर्थे मद्यति इति मद्य इति क्यजन्तः यः धातुः नामधातुः भवति तस्य रूपाणि अस्माभिः उक्तानि साधितानि। ततः प्रत्ययोत्तरपदयोश्च इत्यत्र एकार्थयोः एव इति उच्यते। अतः बहुवचने द्वित्वे वा तु तत्र प्रत्ययोत्तरपदयोश्च इति न भवति। अतः तत्र तु युष्मद्यति अस्मद्यति इति इमानि एव रूपाणि भवन्ति। अनयोः नाम युष्मद्य अस्मद्य इत्यनयोः अपि सर्वाणि रूपाणि अस्माभिः उक्तानि। ततः गिरम् आत्मनः इच्छति गीर्यति, पुरमात्मनः इच्छति पूर्यति इति उदाहरणानि अत्र दृष्टानि। ततः उक्तं यत् हलिच इति धातोः इत्येव भवति, यस्य तु धातुत्वं नास्ति दिव इति शब्दस्वरूपस्य अव्युत्पन्नस्य। तत्र तु दिवमिच्छति दिव्यति इत्येव भवति, तत्र दीर्घो न भवति इत्युक्तं। ततः तत्र मूले उक्तं यत् इह पुरमिच्छति पूर्यति इति माधवोक्तं प्रत्युदाहरणं चिन्त्यं पूर्गिरोः साम्यात् दीव्यति इति दीर्घस्तु प्राचः प्रामादिक एव इति तत्र उक्तम्। तत्र प्रकारान्तरेण दीव्यति इत्यपि व्याख्यायां साधितं तत्र, परन्तु तत्र रूपान्तराणि भवन्ति। सत्यं, दीव्यति इति न भवति, रूपान्तराणि भवन्ति। द्यूयति इति, देयति इत्यादीनि रूपाणि तत्र क्विपि विचि च अस्माभिः व्याख्यायां दृष्टानि। दीव्यति इति नामधातु दीव्य इति तु प्रामादिकत्वमेव भजते इति व्याख्यातुः ग्रन्थकर्तुः मतं। ततः अमुम् आत्मनः इच्छति इत्येतस्मिन् अर्थे अदस्यति इति रूपम् अस्माभिः साधितं। ततः कर्तारमात्मनः इच्छति इत्येतस्मिन् अर्थे कर्तृक्यं तत्र रीङ्कृतः इत्यनेन ऋवर्णस्य स्थाने रीङ्आदेशे सति कर्त्रीया इति सिद्धे इमानि रूपाणि तत्र सिद्धानि। ततः अग्रे गार्ग्यम् आत्मनः इच्छति इत्येतस्मिन् अर्थे तत्र गार्गीयति इति रूपं साधितं। तत्र उक्तं यत् क्यच्योश्च इति आपत्यस्य ञयः यकारस्य लोपः भवति इत्युक्तं। कृतेयलोपे ततः तत्र क्यचि च इत्यनेन इत्वं भवति। अतः गार्गीय इति क्यजन्तः नाम धातुः अत्र सम्पन्नः भवति। गार्गीयति, गार्गीयतः, गार्गीयन्ति इत्यादीनि रूपाणि भवन्ति इत्युक्तम्। गार्गीयति इत्यत्र रूपाणि अस्माभिः वक्तव्यानि सन्ति, रूपाणि न उक्तानि सन्ति, परन्तु नामधातुः गार्गीय इति भवति इति तु अस्माभिः पूर्वं गतपाठे साधितम्। गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः आसन्। अदस्यति इति अमुमात्मनः इच्छति इत्यर्थे अदस् शब्दात् क्यचि सुपो लुकालुप्तत्वाद् विभक्तिपरकत्वाभावान्नत्यदाद्यत्वं सान्तत्वान्नोत्वमत्वे न क्ये इति नियमेन पदान्तत्वाभावान्न सस्यरुत्वमिति भावः
कर्तृशब्दात् क्यचिविशेषमाः रीङ्कृत इति गार्ग्यशब्दात् क्यचिविशेषमाः क्यच्योश्चेति आपत्यस्य ञो यकारस्य लोप इति भावः कृते यलोपे क्यचिच इत्यकारस्य ईत्वं मत्वा आह गार्गीयतीति इति। एतावत् पर्यन्तश्च व्याख्याभागः अस्माभिः गते पाठे स्पृष्टः। अधुना तावत् अस्मत् क्रमे अयम् अस्माकं प्रवृत्तः पाठः, द्वितीयः पाठः नामधातुप्रकरणस्य आसीत्। अधुना तावत् अस्मत् क्रमे तिङन्ते नामधातुप्रकरणस्यास्य तृतीयः पाठः तत्र आरब्धो भवति। अस्य रूपाणि वयं गार्गीय इति क्यजन्तस्य रूपाणि अधुना आदौ वदामः। लटि गार्गीयति, गार्गीयतः, गार्गीयन्ति, गार्गीयसि, गार्गीयत्थः, गार्गीयथ, गार्गीयामि, गार्गीयावः, गार्गीयामः। लिटि तत्रापि क्रीलिटि गार्गीयाञ्चकार, गार्गीयाञ्चकृतुः, गार्गीयाञ्चक्रुः, गार्गीयाञ्चकर्थ, गार्गीयाञ्चकृतुः, गार्गीयाञ्चक्र, गार्गीयाञ्चकार, गार्गीयाञ्चकृप, गार्गीयाञ्चकृम। भुविलिटि गार्गीयां बभूव, गार्गीयां बभूवतुः, गार्गीयां बभूवुः, गार्गीयां बभूविथ, गार्गीयां बभूवथुः, गार्गीयां बभूव, गार्गीयां बभूव, गार्गीयां बभूविव, गार्गीयां बभूविम। असिलटि गार्गीयामास, गार्गीयामासतुः, गार्गीयामासुः, गार्गीयामासिथ, गार्गीयामासथुः, गार्गीयामास, गार्गीयामास, गार्गीयामासिव, गार्गीयामासिम। लुटि गार्गीयिता, गार्गीयितारौ, गार्गीयितारः, गार्गीयितासि, गार्गीयितास्थः, गार्गीयितास्थ, गार्गीयितास्मि, गार्गीयितास्वः, गार्गीयितास्मः। लुटि गार्गीयिष्यति, गार्गीयिष्यतः, गार्गीयिष्यन्ति, गार्गीयिष्यसि, गार्गीयिष्यथः, गार्गीयिष्यथ, गार्गीयिष्यामि, गार्गीयिष्यावः, गार्गीयिष्यामः। लोटि गार्गीयतु, गार्गीयतात्, गार्गीयतां, गार्गीयन्तु, गार्गीया, गार्गीयतात्, गार्गीयतं, गार्गीयता, गार्गीयाणि, गार्गीयाव, गार्गीयाम। ततः लङि अगार्गीयत्, अगार्गीयताम्, अगार्गीयन्, अगार्गीयः, अगार्गीयतम्, अगार्गीयत, अगार्गीयम्, अगार्गीयाव, अगार्गीयाम। विधिलिङि गार्गीयेत्, गार्गीयेतां, गार्गीयेरन्, गार्गीयेथ, क्षन्तव्यः गार्गीयेत्, गार्गीयेतां, गार्गीयेयुः, गार्गीयेः, गार्गीयेतं, गार्गीयेत, गार्गीयेयं, गार्गीयेव, गार्गीयेम। आशिलिङि गार्गीयात्, गार्गीयास्तां, गार्गीयासुः, गार्गीयाः, गार्गीयास्तं, गार्गीयास्त, गार्गीयासं, गार्गीयास्व, गार्गीयास्म। लुङि अगार्गीयीत्, अगार्गीयिष्टाम्, अगार्गीयिषुः, अगार्गीयीः, अगार्गीयिष्टम्, अगार्गीयिष्ट, अगार्गीयिषम्, अगार्गीयिष्व, अगार्गीयिष्म। लृङि अगार्गीयिष्यत्, अगार्गीयिष्यताम्, अगार्गीयिष्यन्, अगार्गीयिष्यः, अगार्गीयिष्यतम्, अगार्गीयिष्यत, अगार्गीयिष्यम्, अगार्गीयिष्याव, अगार्गीयिष्याम। इमानि रूपाणि भवन्ति। ततः अग्रे वात्सीयति इति उक्तं। तर्हि वात्स्यशब्दात् क्यचि पूर्ववत् नाम तत्र वात्स्यम् आत्मनः इच्छति एवं खलु इत्येतस्मिन् अर्थे तत्र यथा पूर्वं प्रक्रिया तद्वत् अत्रापि वात्स्य क्यच्। अपि च तत्र नाम अम् यः वर्तते वात्स्य अम् य इत्यवस्थायां यम् अम् इत्येतस्य सोधातुप्रातिपदिकः इत्यनेन लुक् भवति। वात्स्य य इति अवशिष्यते। क्यच्योश्च इत्यनेन सूत्रेण ञयः लुक् क्यचि च इत्यनेन
ज्ञयः यकारस्य लुक् क्यचिच इत्यनेन वात्स इत्यत्र यः अकारः तस्य ईत्वं भवति। वात्सीय इति क्यजन्तः नामधातुः सम्पन्नः भवति। अतः लाघवेन व्याख्यात्रा उक्तं वात्स्यशब्दात् क्यचि पूर्ववत् इति रूपाणि वदामः। लटि वात्सीयति, वात्सीयतः, वात्सीयन्ति, वात्सीयसि, वात्सीयत्थः, वात्सीयथ, वात्सीयामि, वात्सीयावः, वात्सीयामः। लिटि तत्र क्रीलिटि वात्सीयाञ्चकार, वात्सीयाञ्चक्रतुः, वात्सीयाञ्चक्रुः, वात्सीयाञ्चकर्थ, वात्सीयाञ्चक्रतुः, वात्सीयाञ्चक्र, वात्सीयाञ्चकार, वात्सीयाञ्चक्र, वात्सीयाञ्चकृव, वात्सीयाञ्चकृम। भुविलिटि वात्सीयां बभूव, वात्सीयां बभूवतुः, वात्सीयां बभूवुः, वात्सीयां बभूविथ, वात्सीयां बभूवथुः, वात्सीयां बभूव, वात्सीयां बभूव, वात्सीयां बभूविव, वात्सीयां बभूविम। असिलिटि वात्सीयामास, वात्सीयामासतुः, वात्सीयामासुः, वात्सीयामासिथ, वात्सीयामासथुः, वात्सीयामास, वात्सीयामास, वात्सीयामासिव, वात्सीयामासिम। ततः लुटि वात्सीयिता, वात्सीयितारौ, वात्सीयितारः, वात्सीयितासि, वात्सीयितास्थः, वात्सीयितास्थ, वात्सीयितास्मि, वात्सीयितास्वः, वात्सीयितास्मः। ततः लृटि वात्सीयिष्यति, वात्सीयिष्यतः, वात्सीयिष्यन्ति, वात्सीयिष्यसि, वात्सीयिष्यथः, वात्सीयिष्यथ, वात्सीयिष्यामि, वात्सीयिष्यावः, वात्सीयिष्यामः। लोटि वात्सीयतु, वात्सीयतात्, वात्सीयतां, वात्सीयन्तु, वात्सीया, वात्सीयतात्, वात्सीयतं, वात्सीयत, वात्सीयानि, वात्सीयाव, वात्सीयाम। लङि अवात्सीयत्, अवात्सीयताम्, अवात्सीयन्, अवात्सीयः, अवात्सीयतम्, अवात्सीयत, अवात्सीयम्, अवात्सीयाव, अवात्सीयाम। विधिलिङि वात्सीयेत्, वात्सीयेतां, वात्सीयेयुः, वात्सीयेः, वात्सीयेतं, वात्सीयेत, वात्सीयेयं, वात्सीयेव, वात्सीयेम। आश्रितलिङि वात्सीयात्, वात्सीयास्तां, वात्सीयासुः, वात्सीयाः, वात्सीयास्तं, वात्सीयास्त, वात्सीयासं, वात्सीयास्व, वात्सीयास्म। लुङि अवात्सीयीत्, अवात्सीयिष्टाम्, अवात्सीयिषुः, अवात्सीयीः, अवात्सीयिष्टम्, अवात्सीयिष्ट, अवात्सीयिषम्, अवात्सीयिष्व, अवात्सीयिष्म। लृङि अवात्सीयिष्यत्, अवात्सीयिष्यताम्, अवात्सीयिष्यन्, अवात्सीयिष्यः, अवात्सीयिष्यतम्, अवात्सीयिष्यत, अवात्सीयिष्यम्, अवात्सीयिष्याव, अवात्सीयिष्याम। इमानि रूपाणि अत्र भवन्ति। अग्रे व्याख्याता कथयति कविशब्दात् क्यचि नाम कविम् आत्मनः इच्छति इत्येतस्मिन् अर्थे। तत्र क्यचि विशेषणाः इति कथयति। तर्हि कविम् आत्मनः इच्छति इत्यस्मिन् अर्थे कवि अम् क्यच्, कवि अम् य सुब्लुक् सुबोधातु प्रातिपदिकयोः कवि य विशेषणः किमाः अकृत्सार्वेति मूलप्रश्ने अकृत्सार्वधातुकयोर्दीर्घः इति दीर्घः नाम अकृत्सार्व इति सूत्रस्य इङ्गितमेव कृतमस्ति इति दीर्घः कवीयति इति भवति। सम्यक्। तर्हि रूपाणि वदामः। कवीयति, कवीयतः, कवीयन्ति, कवीयसि, कवीयत्थः, कवीयथ, कवीयामि, कवीयावः, कवीयामः। लिटि कवीयाञ्चकार, कवीयाञ्चक्रतुः, कवीयाञ्चक्रुः, कवीयाञ्चकर्थ, कवीयाञ्चक्रतुः, कवीयाञ्चक्र, कवीयाञ्चकार, कवीयाञ्चकृव, कवीयाञ्चकृम। भुविलिटि कवीयां बभूव, कवीयां बभूवतुः, कवीयां बभूवुः, कवीयां बभूविथ, कवीयां बभूवथुः, कवीयां बभूव, कवीयां बभूव, कवीयां बभूविव, कवीयां बभूविम। असिलिटि
कवीयामास कवीयामासतुः कवीयामासुः कवीयामासिथ कवीयामासथुः कवीयामास कवीयामास कवीयामासिव कवीयामासिम लुटि कवीयिता कवीयितारौ कवीयितारः कवीयितासि कवीयितास्थः कवीयितास्थ कवीयितास्मि कवीयितास्वः कवीयितास्मः लृटि कवीयिष्यति कवीयिष्यतः कवीयिष्यन्ति कवीयिष्यसि कवीयिष्यथः कवीयिष्यथः कवीयिष्यामि कवीयिष्यावः कवीयिष्यामः लोटि कवीयतु कवीयतात् कवीयतां कवीयन्तु कवीय कवीयतात् कवीयतं कवीयत कवीयानि कवीयाव कवीयाम लङि अकवीयत् अकवीयताम् अकवीयन् अकवीयः अकवीयतम् अकवीयत अकवीयम् अकवीयाव अकवीयाम विधिलिङि कवीयेत् कवीयेतां कवीयेयुः कवीयेः कवीयेतं कवीयेत कवीयेयं कवीयेव कवीयेम आशीर्लिङि कवीयात् कवीयास्तां कवीयासुः कवीयाः कवीयास्तं कवीयास्त कवीयासं कवीयास्व कवीयास्म लुङि अकवीयीत् अकवीयिष्टाम् अकवीयिषुः अकवीयीः अकवीयिष्टम् अकवीयिष्ट अकवीयिषम् अकवीयिष्व अकवीयिष्म लृङि अकवीयिष्यत् अकवीयिष्यताम् अकवीयिष्यन् अकवीयिष्यः अकवीयिष्यतम् अकवीयिष्यत अकवीयिष्यम् अकवीयिष्याव अकवीयिष्याम इमानि अत्र रूपाणि भवन्ति। अग्रे विशेषः उच्यते वाच्यति मूले तत्र व्याख्याता कथयति वाच्यशब्दात् क्यचि न क्ये इति नियमेन पदत्वाभावान् न कुत्वं न भवति इति अग्रे वचिस्वपि यजादिनाङ्किति इति सम्प्रसारणं तु न धातोः कार्यमुच्यमानं धातुविहितप्रत्यये एव इति नियमः। धातोः सः प्रत्ययः विहितः भवतु। अत्र तु धातोः प्रत्ययः नास्ति खलु। प्रकृते तु धातोः यः कोऽपि प्रत्ययः न विहितः वर्तते। एवं खलु। प्रकृते यः क्यङ् इति प्रत्ययः वर्तते स तु प्रत्ययः तत्र वाच इति शब्दात् विहितः वर्तते। एवं खलु। क्यजन्तस्य धातुत्वम् अस्ति, परन्तु क्यचः पूर्वम् अमः लुकः अनन्तरं क्यचः पूर्वं यः वाच अस्ति तस्य धातुत्वं नास्ति खलु। खलु धातोरुच्यमानं कार्यं तत्प्रत्यये भवति। नाम धातोः कृते यदि किमपि कार्यम् उच्यते तर्हि ततः विहितप्रत्यये परतः एव भवति इति। अत्र क्यङ् धातोः न विहितः। वाच इति तत्र इति शब्दस्यापि तत्र द्वितीयान्तात् विहितः वर्तते। एवं खलु। अतः अत्र कुत्वं वा सम्प्रसारणं वा न शङ्क्यम्। सम्यक् रूपाणि वदामः। लटि वाच्यति वाच्यतः वाच्यन्ति वाच्यसि वाच्यत्थः वाच्यतः वाच्यामि वाच्यावः वाच्यामः लिटि वाच्याञ्चकार वाच्याञ्चक्रतुः अत्र वाच्य हलः परतः अस्ति खलु यकारः। अतः अत्रापि क्यस्य विभाषा इति अचिरेण पठ्यमानेन सूत्रेण क्यज्लोपविकल्पः। अतः लोपपक्षे वाच्याञ्चकार वाच्याञ्चक्रतुः वाच्याञ्चक्रुः वाच्याञ्चकर्थ वाच्याञ्चक्रतुः वाच्याञ्चक्र वाच्याञ्चकार वाच्याञ्चकृ वाच्याञ्चकृम। ततः इति तु लोपाभावपक्षे उक्तानि खलु। लोपपक्षे अधुना वदामः वाचाञ्चकार वाचाञ्चक्रतुः वाचाञ्चक्रुः वाचाञ्चकर्थ वाचाञ्चकृथुः वाचाञ्चक्र वाचाञ्चकार वाचाञ्चक्र वाचाञ्चकृ वाचाञ्चकृम भुविलिटि वाच्यां बभूव वाच्यां बभूवतुः वाच्यां बभूवुः वाच्यां बभूविथ वाच्यां बभूवथुः वाच्यां बभूव वाच्यां बभूव वाच्यां बभूविव वाच्यां बभूविम इति यलोपाभावपक्षे।
यलोपपक्षे वाचां बभूव वाचां बभूवतुः वाचां बभूवुः वाचां बभूविथ वाचां बभूवथुः वाचां बभूव वाचां बभूव वाचां बभूविव वाचां बभूविम। ततः तत्र यलोपाभावपक्षे लुटि वाच्यामास वाच्यामा क्षन्तव्यः असि लिटि वाच्यामास वाच्यामासतुः वाच्यामासुः वाच्यामासिथ वाच्यामासथुः वाच्यामास वाच्यामास वाच्यामासिव वाच्यामासिम। यलोपपक्षे वाचामास वाचामासतुः वाचामासुः वाचामासिथ वाचामासत्थुः वाचामास वाचामास वाचामासिव वाचामासिम। लुटि यलोपाभावपक्षे वाच्चिता वाच्चितारो वाच्चितारः वाच्चितासि वाच्चितास्थः वाच्चितास्था वाच्चितास्मि वाच्चितास्वः वाच्चितास्मः। यलोपपक्षे वाचिता वाचितारो वाचितारः वाचितासि वाचितास्थः वाचितास्थ वाचितास्मि वाचितास्वः वाचितास्मः। लृटि यलोपाभावपक्षे वाच्चिष्यति वाच्चिष्यतः वाच्चिष्यन्ति वाच्चिष्यसि वाच्चिष्यथः वाच्चिष्यथ वाच्चिष्यामि वाच्चिष्यावः वाच्चिष्यामः। यलोपपक्षे वाचिष्यति वाचिष्यतः वाचिष्यन्ति वाचिष्यसि वाचिष्यथः वाचिष्यथ वाचिष्यामि वाचिष्यावः वाचिष्यामः। लूटि वाच्यतु वाच्यतात वाच्यतां वाच्यन्तु वाच्यवाच्यतात वाच्यतं वाच्यत वाच्यानि वाच्याव वाच्याम। ततः लङि अवाच्यत अवाच्यताम् अवाच्यन् अवाच्यः अवाच्यतम् अवाच्यत अवाच्यम् अवाच्याव अवाच्याम। विधिलिङि वाच्येत वाच्येतां वाच्येयुः वाच्येह वाच्येतं वाच्येत वाच्येयं वाच्येव वाच्येम। आशीर्लिङि वाच्यात् वाच्यास्तां वाच्यासुः वाच्याः वाच्यास्तं वाच्यास्त वाच्यासं वाच्यास्व वाच्यास्म। लुङि यलोपाभावपक्षे अवाच्यीत अवाच्यिष्टाम् अवाच्यिषुः अवाच्यीः अवाच्यिष्टम् अवाच्यिष्ट अवाच्यिषम् अवाच्यिष्व अवाच्यिष्म। यलोपाभावपक्षे यलोपपक्षे अवाचीत अवाचिष्टाम् अवाचिषुः अवाचीः अवाचिष्टम् अवाचिष्ट अवाचिषम् अवाचिष्व अवाचिष्म। ततः लृङि यलोप अभावपक्षे अवाच्यिष्यत् अवाच्यिष्यताम् अवाच्यिष्यन् अवाच्यिष्यः अवाच्यिष्यतम् अवाच्यिष्यत अवाच्यिष्यम् अवाच्यिष्याव अवाच्यिष्याम। ततः तत्र यलोपपक्षे अवाचिष्यत् अवाचिष्यताम् अवाचिष्यन् अवाचिष्यः अवाचिष्यतम् अवाचिष्यत अवाचिष्यम् अवाचिष्याव अवाचिष्याम। इमानि रूपाणि भवन्ति। अग्रे उच्यते समिध्यति इति मूले पश्यन्तु। समिध्यति कथयति व्याख्यातः समिद्धशब्दात् क्यचि न क्येति नियमेन पदत्वाभावान् न जस्तुं नाम धकारस्य दकारो न भवति इति भावः। समीचीनं। ततः नाम यथा वाचम् आत्मनः इच्छति वाच्यति तद्वत् प्रकृते समिधमात्मनः इच्छति इत्येतस्मिन् अर्थे समिद्ध अम् क्यङ् एवं खलु समिध्य इति धातुः अत्र सिद्धो भवति। एवं खलु। अतः लटि यत्र समिध्यति समिध्यतः समिध्यन्ति समिध्यसि समिध्यथः समिध्यथ समिध्यामि समिध्यावः समिध्यामः। एवं खलु। इदानीम् अग्रे विशेषः उच्यमानः वर्तते। तत्र व्याख्याता कथयति लुटस्तासि इति समिध्य ईता
इति स्थिते यस्य हलः इति नित्यलोपे प्राप्ते सूत्रम् आरभ्यते। एवं खलु। तत्र सूत्रं च्यस्य विभाषा इति। च्यस्य इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। विभाषा इति प्रथमान्तं भवति। सम्यक्। षष्ठम् इदं सूत्रं भवति। व्याख्याता कथयति यस्य हलः इत्यतः हलः इति पञ्चम्यन्तम् अनुवर्तते आर्धधातुके यदि अधिकृतं तदाह हलः परयोः क्यङ्क्यचोः क्यच् क्यङोः इति उच्यते खलु। हलः परयोः क्यच् क्यङोर्लोपो वा स्यात् आर्धधातुके इति उच्यते। हलः परतः क्यच् वा क्यङ् वा अपेक्षितः, ततः परतः आर्धधातुकसंज्ञकः कश्चन अपेक्षितः इत्युच्यते। एवं खलु। कथयति क्यश्तु नात्र गृह्यते। कुतः? लोहितादिडाद्भ्यः क्यशो जन्मिति वक्ष्यमाणतया हलन्तात् तदभावात्। नाम क्यश् इति लोहितादिगणपठितेभ्यः भवति, हलन्तेभ्यः शब्देभ्यो न भवति इति। एवं खलु। तर्हि का स्थितिः वर्तते? समिद्धया इति स्थितिः वर्तते। आर्धधातुकसंज्ञकः कश्चन परतः लिट् वा लुट् वा इति कश्चन ग्राह्यः। प्रकृतिर्लुटः विषये उच्यमानमस्ति। कथयति अग्रे आदेः परस्य। व्याख्याता कथयति अन्तलोपमाशङ्क्याः आदेः परस्य नाम परस्य यद्विहितं तत्तस्य आदेर्बोध्यं। कथयति तथा च समिध अ इता इति स्थिते आह नाम यकारस्य लोपः जातः इति स्थिते आह अतो लोप इति मूले अतो लोपः। एवं खलु। तथा च समिध इता इति स्थिते लघुपदगुणमाशङ्क्याः तस्य स्थानिवत्वात् इति मूले पश्यन्तु। तस्य स्थानिवत्वात् लघुपदगुणो न तस्य स्थानिवत्वात् इति व्याख्याता। क्यच सूत्रे मा एवम् अग्रे कश्चन विषयः अन्यः विशेषः। अस्तु तर्हि लघुपदगुणो न भवति। समिधिता समिध्यता समिद्धिता। एवं खलु। तत्र लिटि अपि एषा व्यवस्था प्रवर्तेत किल। अस्माभिः सर्वत्र इतः पूर्वं तथा उक्तमेव। अत्र समिद् या ततः आम् इति भवति खलु। आम् विधीयते। तिंशित् सार्वधातुकम्। एवं खलु। आर्धधातुकं शेषः तिङ् यः नास्ति षित् यः नास्ति तस्य आर्धधातुकत्वं भवति। अतः आमः अपि आर्धधातुकत्वात् लिटि अपि एषा व्यवस्था भवेदेव किल। लुटि एव विशेषेण उदाहरणं यद्दत्तं लिटि कुतो न दत्तम् इति तु द्रष्टव्यं, चिन्तनीयम्। यतोहि लिटि अपि आर्धधातुकपरकत्वं लभ्यते खलु। यतः धातोरेव सः आम् विधीयते। अतः धातोः विहिताः ये शितः तिङौ वा तेषां तु सार्वधातुकम् अवगम्यते। आमपि षिद्भिन्नः अस्ति खलु, तिङ्भिन्नश्च। अतः अस्यापि आर्धधातुकत्वात् अत्रापि सः विषयः प्रवर्तेत एव। अतः आदौ लिटः वदामः रूपाणि। तत्र यलोपाभावपक्षे समिध्याञ्चकार समिध्याञ्चकृतुः समिध्याञ्चक्रुः। समिध्यान् ग्रन्थकारेण लुटि कः प्रयोगः? ग्रन्थकारेण लुटि लोपपक्षीयं रूपमादौ दत्तमस्ति समिधिता। तदनन्तरं लोपाभावपक्षीयं रूपं पश्चात् दत्तमस्ति। अस्तु तर्हि वयं लिटि तथैव वदामः। आदौ लिटि अपि तथैव वदामः। आदौ यलोपपक्षे वदामः। समिधाञ्चकार समिधाञ्चक्रतुः समिधाञ्चक्रुः समिधाञ्चकर्थ समिधाञ्चक्रतुः समिधाञ्चक्र
समिधान चकार समिधान चकर समिधान चक्रु समिधान चक्रु भूलिटि समिधां बभूव समिधां बभूवतुः समिधां बभूवुः समिधां बभूविथ समिधां बभूवथुः समिधां बभूव समिधां बभूव समिधां बभूविव समिधां बभूविम असिलिटि समिधामास समिधामासतुः समिधामासुः समिधामासिथ समिधामासथुः समिधामास समिधामास समिधामासिव समिधामासिम यलोपाभावपक्षे समिध्याञ्चकार समिध्याञ्चक्रतुः समिध्याञ्चक्रुः समिध्याञ्चकर्थ समिध्याञ्चक्रतुः समिध्याञ्चक्र समिध्याञ्चकार समिध्याञ्चकर समिध्याञ्चकृ समिध्याञ्चकृम ततः भुविलिटि समिध्यां बभूव समिध्यां बभूवतुः समिध्यां बभूवुः समिध्यां बभूविथ समिध्यां बभूवथुः समिध्यां बभूव समिध्यां बभूव समिध्यां बभूविव समिध्यां बभूविम असिलिटि समिध्यामास समिध्यामासतुः समिध्यामासुः समिध्यामासिथ समिध्यामासथुः समिध्यामास समिध्यामास समिध्यामासिव समिध्यामासिम इति इमानि रूपाणि यलोपाभावपक्षे भवन्ति। येन मूले लुटः रूपाणि आदाय लुटः रूपमादाय रूपाणि वदामः। तत्र आदौ यलोपपक्षे समिधिता इति रूपं दत्तमस्ति। समिधिता समिधितारौ समिधितारः समिधितासि समिधितास्थः समिधितास्थः समिधितास्मि समिधितास्वः समिधितास्मः। यलोपाभावपक्षे समिद्धिता समिद्धितारौ समिद्धितारः समिद्धितासि समिद्धितास्थः समिद्धितास्थः समिद्धितास्मि समिद्धितास्वः समिद्धितास्मः। ततः लृटि यलोपपक्षे समिधिष्यति समिधिष्यतः समिधिष्यन्ति समिधिष्यसि समिधिष्यत्थः समिधिष्यथः समिधिष्यामि समिधिष्यावः समिधिष्यामः। समीचीनम्। यलोपाभावपक्षे समिद्धिष्यति समिद्धिष्यतः समिद्धिष्यन्ति समिद्धिष्यसि समिद्धिष्यत्थः समिद्धिष्यथः समिद्धिष्यामि समिद्धिष्यावः समिद्धिष्यामः। समीचीनं। लोटि तु अयं विषयः न प्रवर्तते यतोहि अयं सार्वधातुकलकारः। ततः अपि च लिटि तत्र आर्धधातुके इति अनुवृत्तं खलु। तत्र विषयसप्तमी इत्युच्यते खलु आर्धधातुके विषये अथवा आर्धधातुके विवक्षिते। अतः लिट्लकारोपि आर्धधातुकविषय एव खलु। अतः तत्रापि इदं कार्यम् अवगन्तव्यमेव। अस्तु। लोटि समिध्यतु समिध्यतः समिध्यन्तु क्षन्तव्यः समिध्यतु समिध्यतात् समिध्यतां समिध्यन्तु समिध्यतात् समिध्यतं समिध्यता समिध्यानि समिध्याव समिध्याम लङि असमिध्यत् असमिध्यताम् असमिध्यन् असमिध्यः असमिध्यतम् असमिध्यता असमिध्यम् असमिध्याव असमिध्याम विधिलिङि समिध्येत् समिध्येतां समिध्येयुः समिध्येः समिध्येतं समिध्येता समिध्येयं समिध्येव समिध्येम आशिलिङि समिध्यात् समिध्यास्तां समिध्यासुः समिध्याः समिध्यास्तं समिध्यास्ता समिध्यासं समिध्यास्व समिध्यास्म। एवं खलु इति यलोपपक्षे। समीचीनं। यलोपाभावपक्षे समिध्या तत्र यकारद्वयस्य श्रवणं स्यात्। यलोपपक्षे एकस्य यकारस्य यासुट एव श्रवणं स्यात्। इतः पूर्वम् अस्माभिः आशीलिङि सर्वत्र एकविधमेव रूपम् उक्तं। तत्र अपि यतोहि आशीलिङ्गपि आर्धधातुकविषयः इति कृत्वा तत्रापि अस्माभिः रूपभेदः द्रष्टव्यः। अस्तु। तर्हि पक्षे समिध्यात् समिध्यास्तां समिध्यासुः समिध्याः समिध्यास्तं समिध्यास्ता समिध्यासं समिध्यास्व समिध्यास्म। परन्तु चिन्तयामि यत् पक्षे अपि एकविधमेव रूपं स्यात्। यतोहि यः यकारः वर्तते एकः तस्य लोपो विवर्बलि इत्यनेन लोपे सति पुनरपि एकयकारयुक्तमेव रूपं लभ्येत वा। अतः स एव पक्षः न्याय्यः इति चिन्तयामि। अग्रे भवन्तः सुधीः श्रोतारः अत्र परिष्करणं करिष्यन्ति एव। अस्तु। लुङि लोपपक्षे
असमिधीत् असमिधिष्णाम् नैव, हा सम्यगेव खलु, असमिधीत् असमिधिष्णाम् असमिधिषुः असमिधीः असमिधिष्टम् असमिधिष्टा असमिधिषम् असमिधिष्व असमिधिष्म। लोपाभावपक्षे असमिद्धीत् असमिद्धिष्टाम् असमिद्धिषुः असमिद्धीः असमिद्धिष्टम् असमिद्धिष्टा असमिद्धिषम् असमिद्धिष्व असमिद्धिष्म। सम्यक्। परन्तु एकः विषयः आशीर्लिङ्गे इतोपि चिन्त्यते। यद्यपि लुङ् सम्पन्नः तथापि आशीर्लिङ्गे पुनः मम बुद्धिः जायमाना अस्ति। तत्र यलोपाभावपक्षे ज्ञः यः यकारोत्तरवर्ती अकारः तस्य अतो लोपः इत्यनेन लोपे सति स्थानिवद्भावाश्रयणेन लोपो व्यरवली इति न स्यात्। अतः पक्षे समिध्ययात् नाम द्वियकारयुक्तं रूपमपि स्यात् इत्यपि अहं चिन्तयामि। अतः द्वियकारयुक्तं रूपम् आशीर्लिङ्गे वक्तव्यं भवेत् सर्वत्र इति मम मतिः। अग्रे भवन्तः परिष्करणं करिष्यन्ति एव। अस्तु। लृङ्लकारे यलोपपक्षे असमिधिष्यत् असमिधिष्यताम् असमिधिष्यन् असमिधिष्यः असमिधिष्यतम् असमिधिष्यत् असमिधिष्यत असमिधिष्यम् असमिधिष्याव असमिधिष्याम। लृटि असमिधिष्यत् क्षन्तव्यः लृङि एव यलोपाभावपक्षे असमिधिष्यत् असमिधिष्यताम् असमिधिष्यन् असमिधिष्यः असमिधिष्यतम् असमिधिष्यत असमिधिष्यम् असमिधिष्याव असमिधिष्याम। इमानि रूपाणि भवन्ति। इदानीम् अग्रे कश्चन विशेषः उच्यते। व्याख्याता कथयति क्यच् सूत्रे वार्तिकं पठ्यते। व्याख्याता कथयति क्यच् सूत्रे मान्ताव्येभ्यः प्रतिषेधः इति वार्तिकं। तद् मूले मान्तप्रकृतिकसुबन्तात् अव्ययाच्च क्यच्न इति भाष्योक्तवार्तिकविवरणपुरस्सरं वार्तिकं कौमुद्यां लिखितमस्ति। यद्यपि भाष्ये तु कथमस्ति मान्ताव्ययेभ्यः प्रतिषेधः इति। तस्य किमुक्तं मूले मान्तप्रकृतिकसुबन्तात् अव्ययाच्च, परन्तु मान्ताव्ययेभ्यः नाम तत्र विषयद्वयं विवक्षितमस्ति भाष्ये। मान्तप्रकृतिकं यत् सुबन्तं तस्मात् अव्ययं च यत् तस्मात् च क्यच् न भवति इति। अत एव मान्तप्रकृतिकात् सुबन्तात् च क्यच् न इत्युक्तम्। अग्रे व्याख्याता कथयति मान्तेभ्यः अव्ययेभ्यश्च क्यचः प्रतिषेधः इत्यर्थे पुत्रमात्मनः इच्छति पुत्रीयति इति न स्यात्। एवं खलु, पुत्रौ इच्छति इत्यादावेव स्यात्। कथयति मान्तानि अव्ययानि मान्ताव्ययानि इति कर्मधारयः स्वीक्रियमाणः वर्तते। तेभ्यः इत्यर्थे स्वरिच्छति इत्यत्र क्यचः प्रतिषेधो न स्यात्, यतोहि स्वर इति अव्ययं तु मान्तं नास्ति। अतस्तद्वार्तिकं विवृण्वन्नाह मान्तप्रकृतिकसुबन्तात् अव्ययाच्च क्यच् न इति। एवं खलु, मान्तप्रकृतिकसुबन्तात् नाम तादृशं सुबन्तं यस्य प्रकृतिः मान्ता वर्तते। पुत्र अम् इति तु निष्पन्नं पदं वर्तते। तस्य या प्रकृतिः वर्तते सा प्रकृतिः तु मान्ता नास्ति खलु। सा तु प्रकृतिः अकारान्ता वर्तते खलु। आम्, या तु प्रकृतिरेव मान्ता वर्तते ततस्तु सूतरां क्यचन। तस्य उदाहरणं पठिष्यते। पश्यन्तु, किमिच्छति इदमिच्छति
किम् आत्मनः इच्छति? अत्र प्रकृतिः या अस्ति, किम् इति शब्दस्य, किम् इति पदस्य नपुंसकलिङ्गे स्वीकुर्वन्तु एतं पदं। तर्हि तत्र प्रकृतिः या अस्ति सा मान्ता वर्तते। किम् इति इदम् इत्यत्रापि एवं खलु इति तु अपि च अत्र एतत् नपुंसकलिङ्गे किम् इति इति प्रयुक्तं। वस्तुतः पुल्लिङ्गे स्त्रीलिङ्गे अपि तथैव अवगन्तव्यं। यथा कम् आत्मनः इच्छति, अत्रापि प्रकृतिः तु मान्ता एव खलु किम् इति। काम् आत्मनः इच्छति, अत्रापि न भविष्यति क्यच्। कुतः? यतः प्रकृतिः तु मान्ता एव खलु किम् इति। एवमेव इमम् आत्मनः इच्छति इत्येतस्मिन् अर्थे अपि न भविष्यति, यतोहि इमम् इत्यत्र मूलप्रकृतिः इदम् इति मान्ता एव खलु। अथवा इमाम् आत्मनः इच्छति इत्यत्रापि न भविष्यति, यतः मूलप्रकृतिः मान्ता एव खलु। एवं खलु। अव्ययमस्ति, अग्रे अव्ययस्य प्रतिषेधं प्रदर्शयति। स्वरिच्छति, स्वः आत्मनः इच्छति। स्वः नाम स्वर्गः, अव्ययं तद् रेफान्तम्। अतः अत्रापि क्यच् न भवति। अत्र वाक्यमेव वक्तव्यम् इति भावः। समीचीनम्। इति क्यचः सन्दर्भे इदमपि अवधानं नूनमेव कर्तव्यम्। यत्र प्रकृतिः मान्ता अथवा यत्किमपि अव्ययं वर्तते तस्मात् क्यच् न भवति। सुख आत्मनः क्यच् इत्यर्थे अथवा इत्यनेन सूत्रेण। समीचीनं। व्याख्याता अग्रिमं सूत्रं प्रति इङ्गितं करोति। अशनायोदन्य मूलसूत्रं द्रष्टव्यम्। अशनायोदन्यधनाय बुभुक्षा पिपासा गर्धेषु इत्यस्ति। तत्र अशनायोदन्यधनायाः एवं खलु इति प्रथमाविभक्तेः बहुवचनान्तं वर्तते। बुभुक्षा पिपासा गर्धेषु इति सप्तम्यन्तं, सप्तमीविभक्तेः बहुवचनान्तं वर्तते। व्याख्याता कथयति अशनाय उदन्यधनाय येषां द्वन्द्वः। अशनायश्च उदन्यश्च धनायश्च तेषाम् इतरेतरयोगद्वन्द्वः अत्र भवति। अशनायोदन्यधनायाः इति बहुवचनान्तं पदं भवति प्रथमायाम्। बुभुक्षा भोक्तुम् इच्छा बुभुक्षा भवति, पातुम् इच्छा पिपासा भवति। गर्धः प्रायः आकाङ्क्षा भवति, अग्रे वक्ष्यते। अतः बुभुक्षा च पिपासा च गर्धश्च। बुभुक्षा पिपासा गर्धाः, तेषु बुभुक्षा पिपासा गर्धेषु अत्रापि इतरेतरयोगद्वन्द्वः भवति। क्यजन्ता इति मूले पश्यन्तु। क्यजन्ता निपात्यन्ते इत्युक्तं। व्याख्याता स्पष्टीकरोति एते त्रयः शब्दाः क्रमेण बुभुक्षादिषु अर्थेषु निपात्यन्ते इति। आम्, सर्वमग्रे अर्थानपि सर्वान् कथयन्नस्ति। भोक्तुमिच्छा बुभुक्षा, पातुमिच्छा पिपासा, गर्धः अभिकाङ्क्षा। एवं खलु। गृधुः अपि काङ्क्षायामिति पठितं खलु, अजर्घः इत्यादीनि धुरन्धराणि रूपाणि साधितानि खलु पूर्वं यङ् लुकुप्रकरणे। सः धातुः प्रायः अत्रापि गर्धः इत्यत्रापि भवति इति चिन्तयामि। अस्तु, तर्हि एते त्रयः शब्दाः क्यजन्ताः निपात्यन्ते। तर्हि तत्र अशनायशब्दः बुभुक्षार्थे क्यजन्तः निपात्यते, उदन्यशब्दः पिपासार्थे निपात्यते, धनाय इति शब्दः क्यजन्तः गर्धार्थे निपात्यते इति। एवं खलु कथयति अशनायतीति। मूले क्रमशः रूपाणि दत्तानि खलु। अशनायति, उदन्यति, धनायति,
कथयति अश्यते यत् तदशनं किम् अन्नं तद्भोक्तुम् इच्छति इत्यर्थः इति अर्थो भवति। कथयति क्यचिच इति ईत्वा भावो निपात्यते, अन्यथा क्यचिच इति प्रवर्तते स्म खलु, एवं खलु। अशनायति अकृतसार्वधातुकयोः इति दीर्घः, एवं खलु। दीर्घोऽपि नाम अयं दीर्घोऽपि निपात्यते इति भावः। क्व अशनायति इत्यत्र नकारात् परतः यः अकारः, अन्यथा ईत्वं स्यात् खलु। ईत्वा भावः दीर्घश्च निपात्यते, एवं खलु। अतः पङ्क्तेः स्पष्टतार्थं भवन्तः अत्र च इति योजयितुं शक्नुवन्ति, एवं खलु। अस्तु, ततः अस्तु अत्र आदौ रूपाणि वयं वदामः। लटि अश्ना अशनायति एवम् अशनायति अशनायतः अशनायन्ति, अशनायसि अशनायथः अशनायथः अशनायामि अशनायावः अशनायामः। ह्यस्य विभाषा इति प्रसङ्गः अत्र नास्ति, यतः क्यच् हलन्तात् परतः नास्ति, अतः। ततः अशनायां चकार अशनायां चक्रतुः अशनायां चक्रुः अशनायां चकर्थ अशनायां चक्रतुः अशनायां चक्र अशनायां चकार अशनायां चक्र अशनायां चक्रुव अशनायां चक्रुम। भूलिटि अशनायां बभूव अशनायां बभूवतुः अशनायां बभूवुः अशनायां बभूविथ अशनायां बभूवथुः अशनायां बभूव अशनायां बभूव अशनायां बभूविव अशनायां बभूविम। असिलिटि अशनायामास अशनायामासतुः अशनायामासुः अशनायामासिथ अशनायामासत्थुः अशनायामास अशनायामास अशनायामासिव अशनायामासिम। लुटि अशनायिता अशनायितारौ अशनायितारः अशनायितासि अशनायितास्थः अशनायितास्थः अशनायितास्मि अशनायितास्वः अशनायितास्मः। लृटि अशनायिष्यति अशनायिष्यतः अशनायिष्यन्ति अशनायिष्यसि अशनायिष्यथः अशनायिष्यथः अशनायिष्यामि अशनायिष्यावः अशनायिष्यामः। लोटि अशनायतु अशनायतात् अशनायताम् अशनायन्तु अशनाय अशनायतात् अशनायतम् अशनायत अशनायानि अशनायाव अशनायाम। लङि आशनायत् आशनायताम् आशनायुः आशनायत् आशनायतम् आशनायत् आशनायताम् आशनायन् आर्जादिनम् आटश्च मध्यमपुरुषे आशनायः आशनायतम् आशनायत आशनायम् आशनायाव अशनायाम। विधिनिः अशनायेत् अशनायेताम् अशनायेयुः अशनायेः अशनायेतम् अशनायेत अशनायेयम् अशनायेव अशनायेम। आशिलिङि अशनाय्यात् अशनाय्यास्ताम् अशनाय्यासुः अशनाय्याः अशनाय्यास्तम् अशनाय्यास्त अशनाय्यासम् अशनाय्यास्व अशनाय्यास्म। एवं खलु। ततः लुङि आशनायीत् आशनायीत् आशनायिष्टाम् आशनायिषुः आशनायीः आशनायिष्टम् आशनायिष्ट आशनायिषम् आशनायिष्व आशनायिष्म। लृङि आशनायिष्यताम् आशनायिष्यन् आशनायिष्यः आशनायिष्यतम् आशनायिष्यत आशनायिष्यम् आशनायिष्याव आशनायिष्याम। समीचीनं। ततः अग्रे कथयति उदन्यतीति उदकं पातुमिच्छति इत्यर्थः व्याख्यातः। उदकस्य उदन्नादेशः निपात्यते न लोपाभावश्च न लोपः तत्र न जायते इति भावः। अन्यथा
पदत्वे सति नक्ये इत्यनेन पदत्वे सति न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रवृत्तिः भवति स्म खलु। सम्यक् रूपाणि वदामः। लटि उदन्यति उदन्यतः उदन्यन्ति उदन्यसि उदन्यत्थः उदन्यथ उदन्यामि उदन्यावः उदन्यामः। समीचीनम्। ततः लिटि उदन्याञ्चकार उदन्याञ्चक्रतुः उदन्याञ्चक्रुः उदन्याञ्चकर्थ उदन्याञ्चक्रतुः उदन्याञ्चक्र उदन्याञ्चकार उदन्याञ्चकृव उदन्याञ्चकृम। भूलिटि उदन्यां बभूव उदन्यां बभूवतुः उदन्यां बभूवुः उदन्यां बभूविथ उदन्यां बभूवत्थुः उदन्यां बभूवः उदन्यां बभूव उदन्यां बभूविव उदन्यां बभूविम। असिलिटि उदन्यामास उदन्यामासतुः उदन्यामासुः उदन्यामासिथ उदन्यामासत्थुः उदन्यामास उदन्यामास उदन्यामासिव उदन्यामासिम। सम्यक्। अत्र अपि यद्यपि क्यच् नकारात् परतः वर्तते तथापि अयं निपातितः खलु, न विहितः वर्तते। अत्र क्यचत् अयं तु निपातितः वर्तते। अतः विधानाभावात् ह्यस्य च इत्येतस्य प्रकृते प्रवृत्तिः न स्यात् इति एकः पक्षः भवितुमर्हति। अस्तु, निपातितः चेदपि क्यच् तु अस्ति एव खलु तत्र। क्यच् कल्प्यते तु निश्चयेन खलु तत्र। अतः क्यच नाम यलोपपक्षीयमपि एकं रूपं स्यात् इत्यपि एकः पक्षः भवितुम् अर्हति। परन्तु अस्मिन् विषये व्याख्याने तथा किमपि न दृश्यते। अतः वयं सद्यः अत्र क्यस्य विभाषा इति नाश्रयन्तः स्मः। अस्तु। लुटि उदन्यिता उदन्यितारौ उदन्यितारः उदन्यितासि उदन्यितास्थः उदन्यितास्थ उदन्यितास्मि उदन्यितास्वः उदन्यितास्मः। लृटि तत्र उदन्यिष्यति उदन्यिष्यतः उदन्यिष्यन्ति उदन्यिष्यसि उदन्यिष्यत्थः उदन्यिष्यथ उदन्यिष्यामि उदन्यिष्यावः उदन्यिष्यामः। लोटि उदन्यतु उदन्यतात् उदन्यताम् उदन्यन्तु उदन्य उदन्यतात् उदन्यतम् उदन्यत उदन्यानि उदन्याव उदन्याम। ततः लङि आडजादिनाम् आटश्चति स्मर्तव्यम्। औदन्यत् औदन्यताम् औदन्यन् औदन्यः औदन्यतम् औदन्यत औदन्यम् औदन्याव औदन्याम। विधिलिङ् उदन्येत् उदन्येताम् उदन्येयुः उदन्येः उदन्येतम् उदन्येत उदन्येयम् उदन्येव उदन्येम। आशीर्लिङ्गि उदन्यात् उदन्यास्ताम् उदन्यासुः उदन्याः उदन्यास्तम् उदन्यास्त उदन्यासम् उदन्यास्व उदन्यास्म। लुङि औदन्यीत् औदन्यिष्टाम् औदन्यिषुः औदन्यीः औदन्यिष्टम् औदन्यिष्ट औदन्यिषम् औदन्यिष्व औदन्यिष्म। लृङि औदन्यिष्यत् औदन्यिष्यताम् औदन्यिष्यन् औदन्यिष्यः औदन्यिष्यतम् औदन्यिष्यत औदन्यिष्यम् औदन्यिष्याव औदन्यिष्याम। सम्यक्। अग्रे गर्धार्थे धनाय इति यः शब्दः निपातितः तद्विषये कथयति व्याख्याता। धनायति इति कथयति जीवनार्थं सत्यपि धने अधिकं धनं वाञ्छति इत्यर्थः। ईत्वा भावो निपात्यते एवं खलु। अतः तत्र धनायति धनायतः धनायन्ति धनायसि धनायत्थः धनायथ धनायामि धनायावः धनायामः इति लटि। लिटि धनायाञ्चकार धनायाञ्चक्रतुः धनायाञ्चक्रुः धनायाञ्चकर्थ धनायाञ्चक्रतुः धनायाञ्चक्र धनायाञ्चकार धनायाञ्चक्र धनायाञ्चकृव धनायाञ्चकृम। भूलिटि
धनायां बभूव धनायां बभूवतुः धनायां बभूवुः धनायां बभूविथ धनायां बभूवत्थुः धनायां बभूव धनायां बभूव धनायां बभूविव धनायां बभूविम असिरिटि धनायामास धनायामासतुः धनायामासुः धनायामासिथ धनायामासत्थुः धनायामास धनायामास धनायामासिव धनायामासिम लुटि धनायिता धनायितारौ धनायितारः धनायितासि धनायितास्थः धनायितास्थ धनायितास्मि धनायितास्वः धनायितास्मः लृटि धनायिष्यति धनायिष्यतः धनायिष्यन्ति धनायिष्यसि धनायिष्यत्थः धनायिष्यथ धनायिष्यामि धनायिष्यावः धनायिष्यामः लोटि धनायतु धनायतात् धनायतां धनायन्तु धनाय धनायतात् धनायतं धनायत धनायानि धनायाव धनायाम ततः लङि अधनायत् अधनायताम् अधनायन् अधनायः अधनायतम् अधनायत अधनायम् अधनायाव अधनायाम विधिलिङि धनायेद् धनायेतां धनायेयुः धनायेः धनायेतं धनायेत धनायेयं धनायेव धनायेम आशीर्लिङ्गे धनाय्याद् धनाय्यास्तां धनाय्यासुः धनाय्याः धनाय्यास्तं धनाय्यास्त धनाय्यासन् धनाय्यास्व धनाय्यास्म लुङि अधनायीत् अधनायिष्टाम् अधनायिषुः अधनायीः अधनायिष्टम् अधनायिष्ट अधनायिषम् अधनायिष्व अधनायिष्म लृङि अधनायिष्यत् अधनायिष्यताम् अधनायिष्यन् अधनायिष्यः अधनायिष्यतम् अधनायिष्यत अधनायिष्यम् अधनायिष्याव अधनायिष्याम इमानि रूपाणि भवन्ति। अग्रे प्रत्युदाहरणचर्चा अधुना क्रियमाणा अस्ति। व्याख्याता कृते अशनीयति मूले उक्तं खलु बुभुक्षादौ किं नाम एते अर्थाः यदि न सन्ति तर्हि तु एते शब्दाः केजन्ताः न निपात्यन्ते येषु अर्थेषु एव एते केजन्ताः निपात्यन्ते इति भावः अशनाय उदन्य धनाय अन्यथा न कथयति अशनीयति उदगीयति धनीयति इति अस्ति खलु मूले कथयति अशनीयति इति कथयति अशनम् अन्नं तत् सङ्गृहीतुमिच्छति अशनम् आत्मनः इच्छति आत्मनः कृते किमर्थम् इच्छति तस्य सङ्ग्रहः भवतु कष्टकार्य तत् भोक्तव्यम् अतः परन्तु व्याख्यातः तु अन्यदेव कथयति सङ्गृहीतुमिच्छति वैश्वदेवाद्यर्थम् इत्यर्थः नाम विशेष अनुष्ठानादिनिमित्तम् अशनं नाम अन्नं सङ्गृहीतुम् इच्छति नाम वस्तुतः विग्रहस्तु तथैव वक्तव्यः अशनम् आत्मनः इच्छति परन्तु तत्रापि आत्मनः कृते नाम इच्छति चेदपि तत्र वैश्वदेवादिकर्माणि तेन कर्तव्यानि सन्ति तत्र परोक्षतया आत्मार्थमेव तद् वस्तुतः मम मङ्गलं भवतु मम तत्र सर्वविधरीत्या तत्र कल्याणं भवतु एतदर्थं वैश्वदेवादीनि अनुष्ठानानि कर्तव्यानि वर्तन्ते तत्र अन्नम् अपेक्षितम् एवं खलु केषुचित् यागविशेषेषु अपि एवं रीत्या तण्डुलान्नादीनां पक्वान्नादीनाम् आहुतिः क्रियते खलु क्वचित् पुरोडाशविशेषस्य निर्माणं कृत्वा आहुतिः क्रियते खलु एवं खलु यतः एते अर्थाः न सन्ति चेत् अन्न उदक धन अशन उदक धन एतेभ्यः क्यचित् वक्तव्यः तर्हि सुवात्मनः क्यच इत्यत्रैव खलु गन्तव्यं भविष्यति अतः अशनम् आत्मनः इच्छति इत्येतस्य प्रकृते अर्थतः ग्रहणम् एवं कर्तव्यं नाम अन्नं
अशनं सङ्गृहीतुम् इच्छति। किमर्थं? वैश्वदेवाद्यर्थम् इति अहं चिन्तयन्नस्मि। अस्तु, अत्र यानि उदाहरणानि सम्भवति, नाम यानि रूपाणि भवन्ति, तानि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च। तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एषः तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।